दशमस्कन्धः अथ त्रिपञ्चाशत्तमोऽध्यायः, 53rd chapter from sloka 21. बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः। बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः। बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः। कुण्डिनः कुण्डिनं प्रागाद् गजाश्वरथपत्तिभिः। त्वरितः कुण्डिनं प्रागाद् गजाश्वरथपत्तिभिः। त्वरितः कुण्डिनं प्रागाद् गजाश्वरथपत्तिभिः। बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः। त्वरितः कुण्डिनं प्रागाद् गजाश्वरथपत्तिभिः। भीष्मकन्यावरारोहा काङ्क्षन्त्यागमनं हरेः। भीष्मकन्यावरारोहाकाङ्क्षन्त्यागमनं हरेः। भीष्मकन्यावरारोहाकाङ्क्षन्त्यागमनं हरेः। पत्तिमपश्यन्ती द्विजस्याचिन्तयत्तदा। प्रत्यापत्तिमपश्यन्ति द्विजस्याचिन्तयत्तदा। प्रत्यापत्तिमपश्यन्ति द्विजस्याचिन्तयत्तदा। भीष्मकन्यावरारोहाकाङ्क्षन्त्यागमनं हरेः। प्रत्यापत्तिमपश्यन्ति द्विजस्याचिन्तयत्तदा। मुहो श्रियाम् अन्तरित उद्वाहो मेऽल्पराधसः। अहोत्रियाम् अन्तरित उद्वाहो मेऽल्पराधसः। अहोत्रियाम् अन्तरित उद्वाहो मेऽल्पराधसः। नागच्छति अरविन्दाक्षो नाहं वेद्यत्र कारणम्। नागच्छत्यरविन्दाक्षो नाहं वेद्यत्र कारणम्। नागच्छत्यरविन्दाक्षो नाहं वेद्यत्र कारणम्। वर्ततेऽद्यापि मत्सन्देशहरो द्विजः। कोऽपि न वर्ततेऽद्यापि मत्सन्देशहरो द्विजः। सोऽपि न वर्ततेऽद्यापि मत्सन्देशहरो द्विजः। अहोत्रियामन्तरित उद्वाहो मेऽल्पराधसः। नागच्छत्यरविन्दाक्षो नाहं वेद्यत्र कारणम्। सोऽपि न वर्ततेऽद्यापि मत्सन्देशहरो द्विजः। मय्यनवद्या त्वा दृष्ट्वा किञ्चिज्जुगुप्सितम्। अपि मय्यनवद्यात्मा दृष्ट्वा किञ्चिज्जुगुप्सितम्। मय्यनवद्यात्मा दृष्ट्वा किञ्चिज्जुगुप्सितम्। मत्पाणिग्रहणे नूनं यातिह कृतोद्यमः। मत्पाणिग्रहणे नूनं नायातिः कृतोद्यमः। मत्पाणिग्रहणे नूनं नायाति कृतोद्यमः। अपि मय्यनवद्यात्मा दृष्ट्वा किञ्चिज्जुगुप्सितम्। मत्पाणिग्रहणे नूनं नायातिः कृतोद्यमः। हृदाया न मे धाता नानुकूलो महेश्वरः। दुर्धगाया न मे धाता नानुकूलो महेश्वरः। दुर्धगाया न मे धाता नानुकूलो महेश्वरः। देवा विमुखा गौरी रुद्राणी गिरिजा सती। देवी वा विमुखा गौरी रुद्राणी गिरिजा सती। देवी वा विमुखा गौरी रुद्राणी गिरिजा सती। दुर्भगाया न मे धाता नानुकूलो महेश्वरः। देवी वा विमुखा गौरी रुद्राणी गिरिजा सती। एवं चिन्तयती बाला गोविन्दहृतमानसा। एवं चिन्तयति बाला गोविन्दहृतमानसा। एवं चिन्तयति बाला गोविन्दहृतमानसा। यत कालज्ञानेत्रे च अश्रुकलाकुले। निमीलयत कालज्ञानेत्रे च अश्रुकुलाकुले। निमीलयत कालज्ञानेत्रे च अश्रुकलाकुले। एवं चिन्तयति बाला गोविन्दहृतमानसा। निमीलयत कालज्ञानेत्रे च अश्रुकलाकुले। एवं बद्ध्वा प्रतीक्षन्त्या गोविन्द आगमनं नृप। एवं बद्ध्वा प्रतीक्षन्त्या गोविन्द आगमनं नृप। एवं बद्ध्वा प्रतीक्षन्त्या गोविन्द आगमनं नृप। वामऊरुर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः। वामऊरुर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः। वामऊरुर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः। एवं बद्ध्वा प्रतीक्षन्त्या गोविन्द आगमनं नृप। वामऊरुर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः। विनिर्दिष्टः स एव द्विजसत्तमः। कृष्णविनिर्दिष्टः स एव द्विजसत्तमः। अथ कृष्णविनिर्दिष्टः स एव द्विजसत्तमः। पुरचरीं देवीं राजपुत्रीं ददर्शः। अन्तःपुरचरीं देवीं राजपुत्रीं ददर्शः। अन्तःपुरचरीं देवीं राजपुत्रीं ददर्शः। अथ कृष्णविनिर्दिष्टः स एव द्विजसत्तमः। अन्तःपुरचरीं देवीं राजपुत्रीं ददर्शः। पापं प्रहृष्टवदनम् अव्यग्रात्मगतिं सती। सातं प्रहृष्टवदनम् अव्यग्रात्मगतिं सति। सातं प्रहृष्टवदनम् अव्यग्रात्मगतिं सति। आलक्ष्यलक्षणाभिज्ञा समपृच्छच्छुतिस्मिता। आलक्ष्यलक्षणाभिज्ञा समपृच्छच्छुचिस्मिता। आलक्ष्यलक्षणाभिज्ञा समपृच्छच्छुचिस्मिता। सातं प्रहृष्टवदनम् अव्याघ्रात्मगतिं सति। आलक्ष्यलक्षणाभिज्ञा समपृच्छच्छुचिस्मिता। आवेदयत् प्राप्तं शशंस यदुनन्दनम्। तस्या आवेदयत् प्राप्तं शशंस यदुनन्दनम्। तस्या आवेदयत् प्राप्तं शशंस यदुनन्दनम्। उक्तं च सत्यवचनम् आत्मोपनयनं प्रति। उक्तं च सत्यवचनम् आत्मोपनयनं प्रति। उक्तं च सत्यवचनम् आत्मोपनयनं प्रति। तस्या आवेदयत् प्राप्तं शशंस यदुनन्दनम्। उक्तं च सत्यवचनम् आत्मोपनयनं प्रति। स्वागतं समाज्ञाय वैदर्भीं हृष्टमानसा। तमागतं समाज्ञाय वैदर्भी हृष्टमानसा। तमागतं समाज्ञाय वैदर्भी हृष्टमानसा। यन्ति ब्राह्मणाय प्रियम् अन्नमाननामसा। न पश्यन्ते ब्राह्मणाय प्रियमन्यन्ननामसा। न पश्यन्ते ब्राह्मणाय प्रियमन्यन्ननामसा। तमागतं समाज्ञाय वैदर्भी हृष्टमानसा। न पश्यन्ते ब्राह्मणाय प्रियम् अन्यन्नमानसा। श्रुत्वा स्वदुहितुः उद्वाहः प्रेक्षणोत्सुकौ। प्राप्तो श्रुत्वा सुदुहितुः उद्वाहः प्रेक्षणोत्सुकौ। प्राप्तो श्रुत्वा सुदुहितुः उद्वाहः प्रेक्षणोत्सुकौ। तूर्यघोषेण रामकृष्णौ समर्हणैः। अभ्यया तूर्यघोषेण रामकृष्णौ समर्हणैः। अभ्यया तूर्यघोषेण रामकृष्णौ समर्हणैः। प्राप्तो श्रुत्वा सुदुहितुः उद्वाहः प्रेक्षणोत्सुकौ। अभ्यया तूर्यघोषेण रामकृष्णौ समर्हणैः। मधुपर्कम् उपानीय वासांसि विरजांसि सः। मधुपर्कमुपानीय वासांसि विरजांसि सः। मधुपर्कमुपानीय वासांसि विरजांसि सः। उपनयनानीय अभीष्टानि विधिवत् समपूजयत्। उपायनानि अभीष्टानि विधिवत् समपूजयत्। उपायनानि अभीष्टानि विधिवत् समपूजयत्। मधुपर्कमुपानीय वासांसि विरजांसि सः। उपायनानि अभीष्टानि विधिवत् समपूजयत्। निवेशनं श्रीमत् उपकल्प्य महामतिः। तयोर्निवेशनं श्रीमत् उपकल्प्य महामतिः। तयोर्निवेशनं श्रीमत् उपकल्प्य महामतिः। उपैजयोः सानुगयोः आदित्यं विदधे यथा। सैन्योः सानुगयोः आदित्यं विदधे यथा। सैन्योः सानुगयोः आदित्यं विदधे यथा। तयोर्निवेशनं श्रीमत् उपकल्प्य महामतिः। ससैन्ययोः सानुगयोः आदित्यं विदधे यथा। राज्ञां समेतानां यथा वीर्यं यथा वयः। एवं राज्ञां समेतानां यथा वीर्यं यथा वयः। एवं राज्ञां समेतानां यथा वीर्यं यथा वयः। यथा बलं यथा वित्तं सर्वै कामैः समर्हयत्। यथा बलं यथा वित्तं सर्वैः कामैः समर्हयत्। यथा बलं यथा वित्तं सर्वैः कामैः समर्हयत्। एवं राज्ञां समेतानां यथा वीर्यं यथा वयः। यथा बलं यथा वित्तं सर्वैः कामैः समर्हयत्। आगतमाकर्ण्य विदर्भपुरवासिनः। कृष्णम् आगतमाकर्ण्य विदर्भपुरवासिनः। कृष्णम् आगतमाकर्ण्य विदर्भपुरवासिनः। आगत्य नेत्राञ्जलिभिः पपुः तन्मुखपङ्कजम्। आगत्य नेत्राञ्जलिभिः पपुः तन्मुखपङ्कजम्। आगत्य नेत्राञ्जलिभिः पपुः तन्मुखपङ्कजम्। कृष्णमागतमाकर्ण्य विदर्भपुरवासिनः। आगत्य नेत्राञ्जलिभिः पपुः तन्मुखपङ्कजम्। तस्यैव भार्या भवितुं रुक्मिण्यार्हति नापरा। अस्यैव भार्या भवितुं रुक्मिण्यर्हति नापरा। अस्यैव भार्या भवितुं रुक्मिण्यर्हति नापरा। असौ अप्यनवध्यात्मा भैष्म्या समुचितः पतिः। असावप्यनवध्यात्मा भैष्म्या समुचितः पतिः। असावप्यनवध्यात्मा भैष्म्या समुचितः पतिः। अस्यैव भार्या भवितुं रुक्मिण्यर्हति नापरा। असावप्यनवध्यात्मा भैष्म्या समुचितः पतिः। चरितं यन्नः तेन तुष्टिस्त्रिलोककृत्। किञ्चित्सुचरितं यन्नः तेन तुष्टस्त्रिलोककृत्। किञ्चित्सुचरितं यन्नः तेन तुष्टस्त्रिलोककृत्। गृह्णातु गृह्णातु वैदर्भ्या पाणिमच्युतः। अनुगृह्णातु गृह्णातु वैदर्भ्या पाणिमच्युतः। अनुगृह्णातु गृह्णातु वैदर्भ्या पाणिमच्युतः। किञ्चित्सुचरितं यन्नः तेन तुष्टस्त्रिलोककृत्। अनुगृह्णातु गृह्णातु वैदर्भ्या पाणिमच्युतः। सर्वं प्रेम कलाबद्धा वदन्ति स्म पुरौकसः। एवं प्रेम कलाबद्धा वदन्ति स्म पुरौकसः। एवं प्रेम कलाबद्धा वदन्ति स्म पुरौकसः। चान्तः पुरात् प्रागात् भटेर्गुप्ताम्बिकालयम्। कन्या चान्तः पुरात् प्रागात् भटेर्गुप्ताम्बिकालयम्। कन्या चान्तः पुरात् प्रागात् भटेर्गुप्ताम्बिकालयम्। एवं प्रेम कलाबद्धा वदन्ति स्म पुरौकसः। कन्या चान्तः पुरात् प्रागात् भटेर्गुप्ताम्बिकालयम्। विनव्ययो द्रष्टुं भवान्या पादपल्लवम्। पद्यामि द्रुष्टुं भवान्या पादपल्लवम् पद्यामि दशयो द्रष्टुं भवान्या पादपल्लवम्। अनुध्यायति सम्यङ् मुकुन्द चरणाम्बुजम्। सा च अनुध्यायति सम्यक् मुकुन्द चरणाम्बुजम्। सा च अनुध्यायति सम्यक् मुकुन्द चरणाम्बुजम्। पद्भ्यां विनिर्ययो दृष्टं भवान्या पादपल्लवम्। सा च अनुध्यायति सम्यक् मुकुन्द चरणाम्बुजम्। मातृभिः सार्धं सखीभिः परिवारिता। मातृभिः सार्धं सखीभिः परिवारिता। मातृभिः सार्धं सखीभिः परिवारिता। युक्ता राजभटैः शूरैः सन्नद्धैरुद्यतायुधैः। युक्ता राजभटैः शूरैः सन्नद्धैरुद्यतायुधैः। युक्ता राजभटैः शूरैः सन्नद्धैरुद्यतायुधैः। शङ्खपनवाहातूर्यभेर्यश्च जज्ञिरे। मृदङ्गशङ्खपनवाहातूर्यभेर्यश्च जज्ञिरे। मृदङ्गशङ्खपनवाहातूर्यभेर्यश्च जज्ञिरे। यतवान् मातृभिः सार्धं सखीभिः परिवारिता। भोक्ता राजभटैः शूरैः सन्नद्धैरुद्यतायुधैः। मृदङ्गशङ्खपनवाहातूर्यभेर्यश्च जज्ञिरे। उपहारबलिभिः वारमुख्या सहस्रशः। प्राणोपहारबलिभिः वारमुख्या सहस्रशः। प्राणोपहारबलिभिः वारमुख्या सहस्रशः। गन्धवस्त्राभरणैः द्विजपत्न्यः कलङ्कृताः। गन्धवस्त्राभरणैः द्विजपत्न्यः स्वलङ्कृताः। गन्धवस्त्राभरणैः द्विजपत्न्यः स्वलङ्कृताः। नानोपहारबलिभिः वारमुख्या सहस्रशः। गन्धवस्त्राभरणैः द्विजपत्न्यः स्वलङ्कृताः। स्तुवन्तश्च स्तुवन्तश्च गायका वाद्यवादकाः। गायन्तश्च स्तुवन्तश्च गायका वाद्यवादकाः। गायन्तश्च स्तुवन्तश्च गायका वाद्यवादकाः। परिवार्यवधूं जग्मुः सूतमागधवन्दिनः। परिवार्यवधूं जग्मुः सूतमागधवन्दिनः। परिवार्यवधूं जग्मुः सूतमागधवन्दिनः। गायन्तश्च स्तुवन्तश्च गायका वाद्यवादकाः। परिवार्यवधूं जग्मुः सूतमागधवन्दिनः। आसाद्य देवी सदनं दौतपादकराम्बुजा। आसाद्य देवी सदनं धौतपादकराम्बुजा। आसाद्य देवी सदनं धौतपादकराम्बुजा। उपस्पृश्य शुचिक्षान्ता प्रविवेश अम्बिकान्तिकम्। उपस्पृश्य शुचिश्रान्ता प्रविवेशाम्बिकान्तिकम्। उपस्पृश्य शुचिश्रान्ता प्रविवेशाम्बिकान्तिकम्। आसाद्य देवी सदनं धौतपादकराम्बुजा। उपस्पृश्य शुचिश्रान्ता प्रविवेशाम्बिकान्तिकम्। मां वै प्रवयसो बालां विधिज्ञा विप्रयोषितः। मे प्रवयसो बालां विधिज्ञा विप्रयोषितः। तां वै प्रवयसो बालां विधिज्ञा विप्रयोषितः। वन्दया चक्रुः भवपत्नीं भवान्विता। भवानीं वन्दया चक्रुः भवपत्नीं भवान्विता। भवानीं वन्दया चक्रुः भवपत्नीं भवान्विता। तां वै प्रवयसो बालां विधिज्ञा प्रिययोषितः। भवानीं वन्दया चक्रुः भवपत्नीं भवान्विताम्। तु अम्बिके वीक्ष्णं स्वसन्तानयुतां शिवाम्। नमस्ये तु अम्बिके भीक्ष्णं स्वसन्तानयुतां शिवाम्। नमस्ये तु अम्बिके भीक्ष्णं स्वसन्तानयुतां शिवाम्। गतिर्मे भगवान् कृष्णस्तम् अनुमोदताम्। भूयात्पतिर्मे भगवान् कृष्णस्तदनुमोदताम्। भूयात्पतिर्मे भगवान् कृष्णस्तदनुमोदताम्। नमस्येतु अम्बिके भीष्णं सततायुतां शिवाम्। भूयात्पतिर्मे भगवान् कृष्णस्तदनुमोदिताम्। गन्धाक्षतैर्धूपैः वासस्सन्माल्यभूषणैः। अद्भिर्गन्धाक्षतैर्धूपैः वासस्सङ्गाल्यभूषणैः। अद्भिर्गन्धाक्षतैर्धूपैः वासस्सङ्गाल्यभूषणैः। दानोपहारबलिभिः प्रदीपावलिभिः पृथक्। दानोपहारबलिभिः प्रदीपावलिभिः पृथक्। दानोपहारबलिभिः प्रदीपावलिभिः पृथक्। अद्भिर्गन्धाक्षतैर्धूपैर्वासैर्गन्धाल्यभूषणैः दानोपहारबलिभिः प्रदीपावलिभिः पृथक्। यत्र प्रियः पतिमतीः तथा तैः समपूजयत्। स्त्रियः पतिमतीः तथा ते समपूजयत्। विप्रस्त्रियः पतिमतीः तथा ते समपूजयत्। भुवनापूपताम्बूलकण्ठसूत्रफलेक्षुभिः। भूपताम्बूलकण्ठसूत्रफलेक्षुभिः। लवणापूपताम्बूलकण्ठसूत्रफलेक्षुभिः। विप्रस्त्रियः पतिमतीः तथा ते समपूजयत्। लवणापूपताम्बूलकण्ठसूत्रफलेक्षुभिः। प्रियस्ता प्रददुः शेषं जुजुराशिषः। तस्यै श्रियस्ता प्रददुः शेषां युजुषुराशिषः। तस्यै श्रियस्ता प्रददुः शेषां युजुषुराशिषः। ताभ्यो देव्यै नमश्चक्रे शेषां तदगृहे वधूः। ताभ्यो देव्यै नमश्चक्रे शेषां तद्गृहे वधूः। ताभ्यो देव्यै नमश्चक्रे शेषां तद्गृहे वधूः। तस्यै श्रियस्ता प्रददुः शेषां युजुषुराशिषः। ताभ्यो देव्यै नमश्चक्रे शेषां तद्गृहे वधूः। मुनिव्रतमतत्यक्त्वा निश्चक्रामाम्बिका गृहात्। मुनिव्रतमतत्यक्त्वा निश्चक्रामाम्बिका गृहात्। मुनिव्रतमतत्यक्त्वा निश्चक्रामाम्बिका गृहात्। प्रगृह्य पाणिना वृत्त्या मृत्तमुद्रोपशोभिना। प्रगृह्य पाणिना वृत्त्या रत्नमुद्रोपशोभिना। प्रगृह्य पाणिना वृत्त्या रत्नमुद्रोपशोभिना। मुनिव्रतमतत्यक्त्वा निश्चक्रामाम्बिका गृहात्। प्रगृह्य पाणिना वृत्त्या रत्नमुद्रोपशोभिना। देवमायामिव वीरमोहिनी। तां देवमायामिव वीरमोहिनीं। तां देवमायामिव वीरमोहिनीं। मध्यमा कुण्डलमण्डितानना। सुमध्यमां कुण्डलमण्डितानना। सुमध्यमां कुण्डलमण्डितानना। श्यामानितम्बार्पितरत्नमेखलाम्। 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 यन्दुस्तनीं कुन्तलशङ्कितेक्षणाम्। यस्तनीं कुण्डलशङ्कितेक्षणाम्। यस्तनीं कुण्डलशङ्कितेक्षणाम्। तां देवमायामिव वीरमोहिनीं। मध्यमां कुण्डलमण्डिताननां। श्यामानितम्बार्पितरत्नमेखलां। व्यञ्जत्स्तनीं कुन्तलशङ्कितेक्षणाम्। स्मितां बिम्बफलाधरद्युतिशोणायमानद्विजकुन्दकुड्बला। स्मितां बिम्बफलाधरद्युतिशोणायमानश्रियकुन्दकुड्मला। शुचिस्मितां बिम्बफलाधरद्युतिशोणायमानद्विजकुन्दकुड्मलाम्। सदा चलन्तीं कलहंसगामिनीं सिञ्चत्कलानूपुर भामशोभिना। सदा चलन्तीं। परहंसगामिनीं सिञ्जत्कलानूपुरधामशोभिनां परातरङ्गीं परहंसगामिनीं सिञ्जत्कलानूपुरधामशोभिनाम्। विलोक्य वीरा मुहुः समागता यशस्विनः तत्कृतहृक्षयार्दिताः। विलोक्य वीरा मुहुः समागता यशस्विनः तत्कृतहृक्षयार्दिताः। विलोक्य वीरा मुहुः समागता यशस्विनः तत्कृतहृक्षयार्दिताः। सुचस्मितां बिल्बफलाधरद्युतिशोणायमानद्विजकुन्दनज्वलाम् पदाधरन्तीं कलहंसगामिनीं सिञ्जत्कलानूपुरधामशोभिनाम्। विलोक्य वीरा मुहुः समागता यशस्विनः तत्कृतहृक्षयार्दिताः। उच्यते नृपतयः तत् उदारः स व्रीडावलोकहृतचेतस उच्चितास्त्राः। वीक्षते नृपतयः तदुदारः स व्रीडावलोकहृतचेतस उज्झितास्त्राः। या वीक्षते नृपतयः तदुदारः स व्रीडावलोकहृतचेतस उज्झितास्त्राः। स्थितौ गजरथाश्वगता विमूढा यात्राञ्चलेन हरये अर्पयतीं त्वशोभा। वेदक्षितौ गजरथाश्वगता विमूढा यात्राञ्चलेन हरये अर्पयतीं सुशोभम्। पेतुक्षितौ गजरथाश्वगता विमूढा यात्राञ्चलेन हरये अर्पयतीं सुशोभम्। या वीक्षते नृपतयः तदुदारः सव्रीडावलोकहृतचेतस उज्झितास्त्राः। वेदोक्षितौ गजरथाश्वगता विमूढा यात्राञ्चलेन हरये अर्पयतीं सुशोभम्। स्थिरं शनैश्चलयति चलपद्मकोशौ। शैवं शनैश्चलयति जलपद्मकोशो। शैवं शनैश्चलयति जलपद्मकोशो। किं तदा भगवतः प्रसवीक्षमाणा। प्राप्यं तदा भगवतः प्रसमीक्षमाणा। प्राप्यं तदा भगवतः प्रसमीक्षमाणा। वामकरजैर अलखानपाङ्गैः। उत्साय वामकरजैः अलकानपाङ्गैः। उत्साय वामकरजैः अलकानपाङ्गैः। तान् ह्रियैक्षत नृपान् ददृशे अच्युतं सा। प्राप्तान् ह्रियैक्षत नृपान् ददृशे अच्युतं सा। प्राप्तान् ह्रियैक्षत नृपान् ददृशे अच्युतं सा। सैवं शनैश्चलयति चलपद्मकोशो। प्राप्तिं तदा भगवतः प्रसमीक्षमाणा। उत्सार्य वामकरजैः अलकानपाङ्गैः। प्राप्तान् ह्रियैक्षत नृपान् ददृशे अच्युतं सा। राजकन्यां रथमारुरक्षतीं जहार कृष्णो द्विषतां समीक्षता। राजकन्यां रथमारुरक्षतीं जहार कृष्णो द्विषतां समीक्षताम्। तां राजकन्यां रथमारुरक्षतीं जहार कृष्णो द्विषतां समीक्षताम्। मुखं समारोप्य सुपर्णलक्षणं राजन्यचक्रं परिभूय माधवः। रथं समारोप्य सुवर्णलक्षणं राजन्यचक्रं परिभूय माधवः। रथं समारोप्य सुवर्णलक्षणं राजन्यचक्रं परिभूय माधवः। तां राजकन्यां रथमारुरक्षतीं जहार कृष्णो द्विषतां समीक्षताम्। रथं समारोप्य सुवर्णलक्षणं राजन्यचक्रं परिभूय माधवः। ययौ रामपुरोगमैशनैः। ततो ययो रामपुरोगमैशनैः। ततो ययो रामपुरोगमैशनैः। शृगालमध्यादिव भागवृद्धरिः। शृगालमध्यादिव भागवृद्धरिः। शृगालमध्यादिव भागवृद्धरिः। सम्भाविनः स्वाभिभवं यशक्षयम्। मानिनस्वाभिभवं यशक्षयम् तं मानिनस्वाभिभवं यशक्षयम् परेशरासन्दवशानसेहिरे परेशरासन्धवशानसेहिरे परेशरासन्धवशानसेहिरे भवेदिकस्मान्यश आतधन्वनाम् अहोधिकस्मान्यशातधन्वनाम् अहोधिकस्मान्यशातधन्वनाम् प्रेरितं केसरिना मृगैरिव गोपैर्हतं केसरिणां मृगैरिव गोपैर्हतं केसरिणां मृगैरिव ततो ययो रामपुरोगमैशनैः शृगालमध्यादिव भागवद्धरिः सम्मानिनः स्वाभिभवं यशक्षयम् परेशरासन्धवशानसेहिरे अहोदिकस्मान्यशातधन्वनाम् गोपैर्हतं केसरिणां मृगैरिव। श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिणीहरणं नाम त्रिपञ्चाशत्तमोऽध्यायः। उत्तरार्धे रुक्मिणीहरणं नाम।